अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु बृहस्वामरुतः वृष्णिमातरः शुभन्यावाना विदधे सुजग्मयः नमः शूरचक्षसो विश्वेनो देवा अगसागमन्यः भद्रङ्गर्णेभिः शृणुयाम देवा भद्रं वसेमाक्षभिर्जत्राः स्थिरैरङ्गैर्दष्टवागुंसनो निर्वसेमहि महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीरण्यगर्भाभ्यां नमः सजीपुरन्दराभ्यां नमः माता नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः जय देवोदिजयदाय श्रीमन्महागणाधिपतये नमः।